गजाननाय नमः ॐ गणादक्षाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ द्वैमातुराय नमः ॐ सुमुखाय नमः ॐ प्रमुकाय नमः ॐ सन्मुखाय नमः ॐ कृतिने नमः ॐ ज्ञानदीपाय नमः सुखनिधये नमः ॐ सुराध्यक्षाय नमः ॐ सुरारिभिदे नमः ॐ महागणपतये नमः ॐ मान्याय नमः ॐ महान्मान्याय नमः ॐ बृडात्मजाय नमः ॐ पुराणय नमः ॐ पुरुषाय नमः ॐ पूष्णे नमः ॐ पुष्कर्णे नमः ॐ पुण्यकृते नमः ॐ अग्रगण्याय नमः अग्रपूज्याय नमः ॐ अग्रगामिने नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रणाय नमः ॐ सर्ववन्द्याय नमः ॐ महाकालाय नमः ॐ महाबलाय नमः ॐ हिरम्भाय नमः ॐ लम्बजटहराय नमः ॐस्वाग्रिवाय नमः ॐ महोदराय नमः ॐ मदोत्कटाय नमः ॐ महावीराय नमः ॐ मन्त्रिणे नमः ॐ मङ्गलदाय नमः ॐ प्रतामचार्याय नमः ॐ प्रज्ञाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियाय नमः ॐ धृतिमते नमः ॐ मतिमते नमः ॐ कामिने नमः ॐ कपिस्तापनप्रियाय नमः ॐ ब्रह्मचारिणे नमः ॐ ब्रह्मरूपिणे नमः ॐ ब्रह्मविदे नमः ॐ ब्रह्मवन्दिताय नमः ॐ जिष्णवे नमः ॐ विष्णुप्रियाय नमः ॐ भक्तजीविताय नमः जीतमन्मताय नमः ॐ ऐश्वर्यदाय नमः ॐ गुहाध्याय नमः ॐ सिद्धसेविताय नमः ॐ विघ्नकर् ते नमः ॐ विघ्नहर्ते नमः ॐ विश्वे नेत्रे नमः ॐ विराजे नमः ॐ स्वराजे नमः ॐ श्रीपताय नमः ॐ कल्पताय नमः ॐ श्रीमते नमः ॐ शृङ्गारिणे नमः ॐ श्रय नमः ॐ श्रप्रियाय नमः ॐ शीघ्रकारिण्याय नमः ॐ शाश्वताय नमः ॐ शिवानन्दाय नमः ॐ बलोत्थाताय नमः ॐ भक्तनिधये नमः ॐ भगवगम्याय नमः ॐ भगवत्मजाय नमः ॐ महते नमः ॐ मङ्गलदायिने नमः ॐ महेशाय नमः ॐ महिताय नमः ॐ सत्यधर्मिये नमः ॐ सधाधाराय नमः ॐ सत्याय नमः ॐ सत्यपराक्रमाय नमः ॐ शुभाङ्गय नमः ॐ शुभ्रदन्ताय नमः ॐ शुभधया नमः ॐ शुभविग्रहाय नमः ॐ पञ्चपथाकनाशिने नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ विश्वेशाय नमः ॐ विबुधराध्यपधाय नमः ॐ वीरवरग्रगाय नमः ॐ कुमारगुरुवन्ध्याय नमः ॐ कुञ्जरासुरभञ्जराय नमः ॐ वल्लभवल्लभाय भा नमः ॐ वरभयकराम्बुजाय नमः ॐ सुदकलशहस्ताय नमः ॐ सुधकरकलाधाराय नमः ॐ पञ्चहस्ताय नमः ಓಂ ಪ್ರಧಾನೇಶಾಯ ನಮಃ ಓಂ ಪುರಾತನಾಯ ನಮಃ ಓಂ ವರಸಿದ್ಧಿ ವಿನಾಯಕಾಯ ನಮಃ ಈ ಮಂತ್ರವನ್ನು ಅಥವಾ ಶತನಾಮಾವಳಿಯನ್ನ ಪ್ರತಿದಿನ ಪಠಿಸುವುದರಿಂದ ತುಂಬ ಒಳ್ಳೆಯದಾಗುತ್ತದೆ ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಶತನಾಮಾವಳಿಯನ್ನ ಸಂಕಷ್ಟ ದಿನ ಪಠಿಸಿದರೆ ನೀವು ಅಂದುಕೊಂಡಂತಹ ಕೆಲಸಗಳು ಕೂಡ ಯಶಸ್ಸು ಸಾಧಿಸಬಹುದು ನಿಮ್ಮ ಆಸೆ ಕನಸುಗಳು ಕೂಡ ಈಡೇರಬಹುದು ಮತ್ತು ನಿಮ್ಮಲ್ಲಿರುವಂತಹ ಆತ್ಮಸ್ಥೈರ್ಯವನ್ನು ಕೂಡ ಹೆಚ್ಚಿಸಬಹುದು ಮತ್ತು ಗಣೇಶನ ಅನುಗ್ರಹ ಸದಾ ನಿಮ್ಮ ಮೇಲೆ ಇರುತ್ತೆ ಎಂದು ಕೂಡ ಹೇಳಲಾಗುತ್ತದೆ ಎಲ್ಲರಿಗೂ ಕೂಡ ಧನ್ಯವಾದಗಳು